ओम श्री गुरुभ्यो नमः। ओम श्री कृष्णाय परमात्मने नमः। श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः कर्मयोगः। Very good. Now we are practicing chapter 3rd, 42nd verse. Just repeat after me. Indriyani paranyahuh. इन्द्रियाणि पराण्याहुः। इन्द्रियाणि पराण्याहुः। इन्द्रियाणि पराण्याहुः। इन्द्रियेभ्यः परं मनः। इन्द्रियेभ्यः परं मनः। इन्द्रियेभ्यः परं मनः। इन्द्रियेभ्यः परं मनः। इन्द्रियाणि पराण्याहुः। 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 इन्द्रियेभ्यः परं मनः। इन्द्रियेभ्यः इन्द्रियेभ्यः परं मनः। इन्द्रियेभ्यः परं मनः। इन्द्रियेभ्यः परं मनः। इन्द्रियेभ्यः परं मनः। इन्द्रियाणि पराण्याहुः। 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 इन्द्रियेभ्यः परं मनः। मनसस्तु परा बुद्धिः। मनसस्तु परा बुद्धिः। मनसस्तु परा बुद्धिः। मनसस्तु परा बुद्धिः। Manasastu means it that ha sound will be heard when you give and there. Manasastu para buddhihi. मनसस्तु परा बुद्धिः। मनसस्तु परा बुद्धिः। Manasastu para. You try to combine it. Okay. Manasastu para buddhihi. मनसस्तु परा बुद्धिः। मनसस्तु परा बुद्धिः। मनसस्तु परा बुद्धिः। यो बुद्धे यो परतस्तु सः. यो बुद्धे परसस्तु सः। यो बुद्धे परसस्तु सः। यो बुद्धे परसस्तु सः। Very good. But buddhe, here it should be heard. Okay. यो बुद्धे परतस्तु सः. यो बुद्धे परसस्तु सः। यो बुद्धे परसस्तु सः। यो बुद्धे परसस्तु सः। परतस्तु. परतस्तु सः। ओके। यो बुद्धे परतस्तु सः। यो बुद्धे परतस्तु सः। यो बुद्धे परतस्तु सः। Very good. इन्द्रियाणि पराण्याहुः. इन्द्रिया इन्द्रियेभ्यः परं मनः. मनसस्तु परा बुद्धिः. यो बुद्धेः परतस्तु सः. इन्द्रियाणि पराण्याहुः। इन्द्रियेभ्यः परं मनः। मनसस्तु परा बुद्धिः। बुद्धि यो बुद्धे परतस्तु सः। इन्द्रियाणि पराण्याहुः। इन्द्रियेभ्यः परं मनः। मनसस्तु परा बुद्धिः। यो बुद्धे परतस्तु सः। इन्द्रियाणि पराण्याहुः। पराण्याहुः. इन्द्रियाणि पराण्याहुः। इन्द्रियेभ्यः परं मनः। मनसस्तु परा बुद्धिः। यो बुद्धे परतस्तु सः। Very good. One more time we will tell. Okay. I will tell. Repeat. इन्द्रियाणि पराण्याहुः. इन्द्रियेभ्यः परं मनः. मनसस्तु परा बुद्धिः. यो बुद्धेः परतस्तु सः.
इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः बुद्धे यो बुद्धे परतस्तु सः One more time. इन्द्रियाणि पराण्याहुः Indriyani, not indriyani paranyahu. ओके इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनस् मनस् Manasastu. मनसस्तु परा बुद्धिः यो बुद्धे परतस्तु सः One more time. इन्द्रियाणि पराण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धे परतस्तु सः Very good. Hari Om Tat Sat.